कार्यकर्तृभ्यः भवद्भ्यः सर्वेभ्यः हार्दं स्वागतम् अस्मिन् भारतीपूजामहोत्सवे। भारती इति पदम् अत्यन्तं महत्त्वपूर्णं पदं भवति। भारती इति पदेन एका देवी सरस्वती विद्याप्रदायिनी इति वयं सर्वे स्वीकुर्मः जानीमः। किञ्च ततोपि को कश्चन विशेषः भारती इति पदे द्रष्टुं शक्यते, चिन्तितुं शक्यते। यथा वयं वदामः भारत भारतः, वयं सर्वे भारतीयः भारतीयाः इति वदामः उत भारतः इति वदामः। यदि अहं भारतीयः तर्हि भारतः अन्यः भवति, तत्सम्बन्धी अहं कश्चन। अहं मन्ये प्रत्येकः अस्मासु प्रत्येकः अपि स्वयं भारतः। यत्र भारताः वसन्ति सः देशः भारत इति नाम्ना प्रसिद्धो भवति। भा इत्यस्य अर्थः प्रकाशः, भा इत्यस्य अर्थः प्रकाशः, भाति भा धातुः, तस्मात् धातोः निष्पन्नः। यथा वयं वदामः प्रभा, प्रभा इति कथनेन सर्वे जानन्ति सूर्यप्रभा। यथा वयं वदामः इदानीम् अत्र विराजते सभा, अत्रापि भा अस्ति। सहिता भा, केन सहिता? धर्मेण सहिता। तस्मात् महाभारते वदन्ति न सा सभा यत्र न सन्ति वृद्धाः, वृद्धा न ते येन वदन्ति धर्मम्। यत्र धर्मचिन्तनं भवति अधर्मस्य निरासः, अधर्मस्य खण्डनम्, अधर्मस्य त्यागः, धर्मस्य बोधः, धर्मे प्रीतिः, धर्माचरणे निष्ठा, धर्मस्य प्रवचनं, धर्मस्य श्रवणं, धर्मस्य पठनं यत्र भवति सा सभा। ये धर्मं वदन्ति, ये धर्मं आचरन्ति, ये धर्मं जानन्ति, ये धर्मं प्राप्तुमिच्छन्ति ते एव वृद्धाः। यः धर्मं न वदति, धर्मकथने यस्य मनसि भीतिः भवति अथवा संकोचः भवति अथवा लज्जा भवति अथवा ग्लानिः भवति सः बालः एव। भवतु सः पञ्चाशत् वर्षीयः, षष्टिवर्षीयः, सप्ततिवर्षीयः, शतवर्षीयो वा भवतु, सः बालः एव। वृद्धः कः? यः निर्भयतया प्रेम्णा धर्मं वदति, एवं धर्मानुरागिणः। यत्र एकीभूय अधर्मस्य खण्डनाय त्यागाय चिन्तनं कुर्वन्ति
सह समूह सभा इति अस्तु। तर्हि भा इत्यस्य विचारः चलति, अत्रापि भा अस्ति, सभा धर्मेण सहिता भा प्रभा, तद्वत् भारतः। तर्हि भा इत्यस्य अर्थः ज्ञानं धर्मः इति वक्तुं शक्यते। सामान्यः प्रकाशः यद्यपि भा इति पदेन प्रसिद्धो भवति, तथापि सतु सर्वेषां कृते समानः अस्ति एव। तर्हि भारत इति विशेषतया अन्यान् विहाय केवलं रत्नाकराधौतपतां हिमालयकिरीटिनीं ब्रह्मराजऋषि वर्याढ्यां वन्दे भारतमातरमिति वयं वदामः खलु, तस्मिन् देशस्य तस्य देशस्य एव नाम भारत इति कथं जातम्? यदि सूर्यप्रभा विद्यते इति कारणेन भारतः, स तु सर्वत्र विद्यते, तस्मात् सः अर्थः तत्र नास्ति एव। तत्र केवलं ज्ञानप्रभा धर्मप्रभा, धर्मे ज्ञाने ये निरताः ते भारताः। यदि वयं वेदं पश्यामः, वेदः वदति अग्निमिच्छध्वं भारताः, अहम् अग्निसेवां करोमि, एवम् इच्छां कुरुत हे भारताः। तत्र भारताः इति मनुष्याणां कृते सम्बोधनमस्ति, हे भारताः अग्निम् इच्छध्वम्। तर्हि भारत इति मनुष्यवाचकं पदं वेदे एव प्रसिद्धम्। ततः परं त्रयः भरताः अस्माकं देशे प्रसिद्धाः, ऋषभपुत्रः प्रथमः, शाकुन्तलेयः द्वितीयः, दाशरथिः तृतीयः। त्रयः अपि समुन्नतचरित्राः, तेषां कारणेन देशस्य नाम भारतम् इति केषाञ्चन अभिप्रायः। किञ्च अहं वदामि, भारताः यत्र वसन्ति सः भारतः। भारत इति पदस्य एव स्त्रीप्रत्ययान्तं पदं भारती। एवं यदि पश्यामः तर्हि भारती इत्यस्य अर्थः केवलं सरस्वती इति नैव भवति, अपि तु सर्वापि संस्कृतिः, सर्वापि जीवनपद्धतिः भारती इति पदेन वक्तुं शक्यते। तस्याः भारतभारत्याः भारतभारती इति पदमपि प्रयोक्तुं शक्यते। संस्कृतभारती, लोकभारती, विज्ञानभारती, एवं बहु उपक्रमाः, बहवः उपक्रमाः तत्र सन्ति। अहं वदामि भारतभारती इति नाम्नापि कश्चन उपक्रमः भवेत्, एषः एकः अंशः। अपरः अंशः अपि वदामि, जर्मन् देशस्य भाषा जर्मनी, इङ्ग्लेण्ड् देशस्य भाषा इङ्ग्लिश्, जपान् देशस्य भाषा जपानि, तर्हि भारतदेशस्य भाषा? तर्हि भारती इति भाषायाः अपि नाम भवितुमर्हति। वयम् अन्यानि पदानि प्रयुज्य भारती इति पदं गौणीकृत्य स्व
परिवारे एव कलहं कुर्मः। वस्तुतः सर्वाः भाषाः भारत्याः, भारताः वदन्ति इति कारणेन ताः भारतीः। याः भाषाः भारतैः भाष्यन्ते, लिख्यन्ते, पठ्यन्ते, श्रूयन्ते, सा सर्वाः अपि भारतीः। एवमपि भारतीपदस्य स्वरूपं वक्तुं शक्यते। अपरं लिपिः, अक्षराणि, तत्र नागरी इति, कन्नड इति, पंजाबी इति, तमिळ इति, बंगला इति वदामः। वस्तुतः भारतस्य भाषा भारती, भारत्याः लिपिः अपि भारतीरेव। लिप्याः अपि नाम भारती इति भवितुम् अर्हति। तस्याः भारत्याः, तादृश्याः भारत्याः पूजनं कुतः? यतोहि तया पोषिताः, तया लालिताः, तया पालिताः वयं, तस्मात् तस्याः पूजनं कर्तव्यमिति। प्रतिनित्यं सर्वकर्मसु सर्वकर्मभिः स्मृत्वा अस्मृत्वा, ज्ञात्वा अज्ञात्वा यत्किञ्चित् पूजनं भवति, किञ्च सङ्कल्पपूर्वकं विधिपूर्वकं एकीभूय यदि भारतीस्वरूपचिन्तनपुरस्सरं भारतीपूजनं कुर्मः, तेन भारतानाम् अस्माकं सर्वेषाम् अवश्यं भवेत् कश्चन गुणविशेषः। तादृशं गुणम् आत्मनि प्रतिपादयितुं विद्यमानस्य गुणस्य अभिवृद्धये भारतीपूजनं। अस्माकं सर्वेषां प्रतिज्ञासदृशं गीतम् इतः पूर्वं सर्वैः मिलित्वा पठितम्, तस्य चिन्तनं, तस्य स्मरणं निरन्तरं भवेत्। केवलं पठनमात्रं न भूयात्। तत्र किं वदामः? पठामि संस्कृतं नित्यं। पठामि इति क्रियापदं खलु, तर्हि अहं पठामि, मद्वचः सत्यमस्ति वा असत्यमस्ति इति प्रतिनित्यं चिन्तनीयं। पठामि संस्कृतं नित्यम् इति मया उक्तम्, अहं वदामि पठामि संस्कृतं नित्यम् इति, किञ्च अद्य प्रातः आरभ्य एतावत्पर्यन्तं किमपि पठितं वा? यदि न पठितं तर्हि अहम् असत्यभाषी। भारतः असत्यभाषी भवति वा? यदि अहम् असत्यभाषणं करोमि तर्हि भारतस्य गौरवं नश्यति, यतोहि अहं भारतः, अहं सर्वेषां प्रतिनिधिः। तस्मात् पठामि संस्कृतं नित्यं, तर्हि प्रातः आरभ्य रात्रिपर्यन्तं यत्किञ्चित् एकं पदम्, एकः श्लोकः, एकं पत्रम्, एकं पुटं, स्तोत्रं, किमपि
ప్రతినిత్యం సంస్కృతం అహం అవశ్యం పఠామి. అయం నిశ్చయ తదనుసారేణ ఆచరణం భవతి చేత్ పఠామి సంస్కృతం నిత్యం ఇత్యస్య సాఫల్యం భవత్. అనంతరం కిం వదామః? వదామి సంస్కృతం సదా. సంస్కృతం సదా వదామి. వదామి అహం వదామి. యది వదంతి సంస్కృతం సదా తర్హి అస్మాసు కాపి ప్రతిపత్తిః న స్యాత్. కించ తథా గీతం నాస్తి. వదామి సంస్కృతం సదా. అహం సదా సంస్కృతం వదామి. యద్యద్ వదామి తత్ సర్వం సంస్కృతం అస్మిన్ అర్థే భవతు కదాచిత్ మాస్తు. కించ ప్రతినిత్యం అవశ్యం సంస్కృతం వదామి. ఏషః ఏకః అర్థః. అపరః అర్థః భాషారూపేణ సంస్కృతం యద్యపి క్వచిత్ నశక్యం తథాపి అసంస్కృతం అహం న వదామి. భాషా కాపి భవతు, అహం ఆంగ్లభాషాయాం వా వదామి మాతృభాషాయాం వా వదామి, కించ అసంస్కృతం న వదామి. యతో హి మమ ప్రతిజ్ఞా అస్తి వదామి సంస్కృతం సదా. ప్రాతరారభ్య సాయంకాల పర్యంతం యద్యద్ అహం వదామి తత్ సంస్కృతం భవత్. సంస్కృతం భాషారూపేణ సంస్కృతం, పరిణామరూపేణ చ సంస్కృతం. అగ్రే కిం? ధ్యాయామి సంస్కృతం సమ్యక్. సంస్కృతస్య ధ్యానం నిత్యం కరోతి. సంస్కృతస్య ధ్యానం ఇత్యస్మిన్ విషయే బహు చింతితం చింతితం శక్యతే. సంస్కృతస్య చింతనం ఇత్యస్య తాత్పర్యం కిం? సంస్కృతస్య ధ్యానం ఇత్యస్య తాత్పర్యం కిం? సంస్కృతే విద్యమానం యత్ సాహిత్యం యద్ వాంగ్మయం తస్య అవలోకనం అవలోకన పురస్సరం తత్రత్యం కమపి ఏకం అంశం మనసి నిధాయ తద్విషయే చింతనం తదపి సంస్కృతేన. జ్యేష్ఠ వదంతి యావత్పర్యంతం విచారే సంస్కృతభాషా న భవతి తావత్పర్యంతం లేఖనే భాషణే సంస్కృతభాషా న భవతి. యదా ఏకాంతే మౌనేన చింతనం కుర్మః తదానీం కా భాషా మనసి ఉదేతి? మాతృభాష ఉదేతి వా ఆంగ్లం ఉదేతి వా సంస్కృతం ఉదేతి వా? చింతనీయం. తత్వ అన్యేషాం కృతే స్పష్టం నాస్తి, కేపి న జానంతి. భవాన్ స్వకీయ కార్యక్షేత్రే కార్యం కరోతి. కార్యం యద్యపి ఆంగ్లభాషాయాం అస్తి, కించ తథాపి తద్విషయకం చింతనం సంస్కృతేన సర్వథా అశక్యం వా? సంస్కృతేన చింతనం న కరణీయమితి అస్తి వా? కించిత్ ప్రయత్న యది భవేత్ తర్హి ధ్యాయామి సంస్కృతం సమ్యక్ ఇది సత్యం భవేత్. వందే సంస్కృత మాతరం. అగ్రే అపి అగ్రే కిమస్తి వో? వందే సంస్కృత మాతరం. ఏతం పృచ్చామి. అగ్రే కిమస్తి? సంస్కృతస్య ప్రసారాయ ఏతదేవ అస్తి వా? నై నైజం సర్వం దదామ్యహం సంస్కృతస్య సదా భక్తో వందే సంస్కృత మాతరం. సర్వే అవగచ్చంది వా? నైజం మదీయం సర్వం దదామి. వస్తుతః అత్ర ప్రతిజ్ఞ కా?
नैजं सर्वं ददाम्यहम्। अत्र भारती पूजने गोविंदः किम् अपेक्षते? सर्वं न अपेक्षते, दश प्रतिशतम् अलम्। वर्षे यावत् धनं, यावान् समयः, यावत् कार्यम्, अन्य जीवन क्षेत्रे वयं कुर्मः भवतु, दश प्रतिशतं समयदानं, दश प्रतिशतं द्रव्यदानं, दश प्रतिशतं कार्यकरणं, अलं सर्वमिति प्रतिज्ञा विद्यते। दश प्रतिशतदानेनापि सा भारती सन्तुष्टा भवति, अनेन सर्वं दत्तमिति स्वीकरोति। किं भो अङ्गीकरोति वा दश प्रतिशतं? यदि एषः अस्माकं धर्मः, संस्कृतस्य माध्यमेन अस्माकं यशः, संस्कृतं मम इष्टम् इति यदि वयं चिन्तयामः, तर्हि संस्कृतस्य कृते अस्माभिः कियत् देयं, तद्विषये शुक्राचार्यस्य एकं वचनम् अस्ति। शुक्राचार्यः बलये वदति, बलिराजानं सर्वे जानन्ति खलु, तस्मै वदति, धर्माय यशसे अर्थाय कामाय स्वजनाय च पञ्चधा विभजन वित्तं इहामुत्र च मोदते। विद्यमानस्य वित्तस्य पञ्चधा विभागं कृत्वा एकः भागः धर्माय, एकः भागः यशसे, एकः भागः अर्थाय, एकः स्वजनाय। तर्हि दश प्रतिशतं गच्छति, विंशतिप्रतिशतम् आगच्छति। किञ्च अस्तु, भारतीपूजने दश प्रतिशतम् अलम्। नैजं सर्वं ददाम्यहं, वयं प्रतिवारं गीतं गायामः, प्रतिज्ञां कुर्मः, तस्य चिन्तनं भवेत्। अग्रे वदति, अग्रे किमस्ति? संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानम् आहुतं मन्ये, वन्दे संस्कृतमातरम्, वन्दे भारतमातरम्, वन्दे भारतीं मातरम्। एवमपि वक्तुं शक्यते, वन्दे भारतमातरं, वन्दे भारतीं मातरम्, देशरूपेण भारतमातरं, भाषारूपेण भारतीं मातरं, संस्कृतिरूपेण भारतीं मातरं। केनापि कथितमपि अस्ति, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तत्। भारतदेशस्य विश्वे प्रतिष्ठा अस्ति चेत् द्वाभ्यां, संस्कृतेन संस्कृत्या संस्कृत्या च। अस्तु, तादृशं भारतीपूजनं यथाशक्ति वयं सर्वे कुर्मः। यथा पत्रे लिखितं, यथा आदौ गोविन्देन प्रोक्तं, तथा भारत्याः संस्कृतमातुः सरस्वत्याः वेदे केचन मन्त्राः, तेषु ऋग्वेदसंहितायां भरद्वाजदृष्टषष्ठमण्डले भरद्वाजगोत्रोद्भवस्य कश्चन दिवोदास इति नाम्नः वध्रियश्वपुत्रस्य सरस्वती स्तुतिपरम् एकं सूक्तं प्रसिद्धं विद्यते। तत्र
चतुर्दश मन्त्राः अथवा चतुर्दश्यः ऋचः तेषाम् आदौ पठनं करोमि, अनन्तरं किञ्चित् तद्विषये पश्यामः. ॐ यमददाद्रभसमृणच्युतं दिवो ओदासं वध्यश्वाय दाशुषे याशश्वन्तमाचखादावसं पणिं ताते दात्राणि तविषा सरस्वती इयं शुष्मेभिर्भिसखा इवारुजत्सानुगिरीणां तविषेभिरूर्मिभिः पारावतग्निमवसे सुवृक्तिभिः सरस्वती मा विवासे मधीतिभिः सरस्वती देव निदो निबर्हय प्रजां विश्वस्य मृषयस्य मायिनः उत क्षितिभ्यो वनीरविन्दो विषमेभ्यो अस्रवो वाजिनीवति प्रणो देवी सरस्वती वाजेभिर्वाजिनीवति धीनामवित्र्यवतु यस्त्वा देवि सरस्वत्युपब्रूते धने हिते इन्द्रन्नवृत्रतूर्ये त्वन्देवि सरस्वत्यवाजेषु वाजिनि रदा पूषे वनः सनिम् उतस्यानः सरस्वती घोरा हिरण्यवर्तनिः वृत्रघ्नीवष्टिसुष्टुतिम् यस्या अनन्तो अहृतस्त्वेषश्च रिष्णुरर्णवः अमश्चरतिरोरुवतो सा नो विश्वा अतिद्विषस्वसृरन्या ऋतावरी अतन्नहे वसूर्याः उत नः प्रिया प्रियासु सप्तस्वसा सुजुष्टा सरस्वती स्तोम्याभूत् आपप्रुषी पार्थिवान्युरुरजो अन्तरिक्षम् सरस्वती निदस्पातु त्रिषधस्था सप्तधातुः पञ्चजाता वर्धयन्ती वाजे वाजे हव्याभूत् प्रया महिम्ना महिना सुचेकिते द्युम्नेभिरन्या अपसामपस्तमा रथ इव बृहती विभुवने कृतोपस्तुत्या चिकितुषा सरस्वती सरस्वत्यभिनो ने शिवस्यो मापस्फरी पयसा मान आधक जुषस्वनः सख्या वेश्या च मा त्वत्क्षेत्राण्यरणानि गन्म ॐ एवं सूक्तस्य पाठः भवति. अस्मिन् सूक्ते केचन मन्त्राः गायत्रीछन्दसि, केचन मन्त्राः त्रिष्टुप्छन्दसि एवं सन्ति. वर्षद्वयात् वा वर्षत्रयात् पूर्वं कदाचित् गोविन्दमहोदयस्य गृहे भारतीपूजाकार्यक्रमः आसीत्. तदा तस्य अनुरोधानुसारेण अस्य सूक्तस्य एव प्रथमद्वयोः मन्त्रयोः व्याख्यानं किञ्चित् कृतमिति स्मर्यते. इदानीम् अग्रे किञ्चित् पश्यामः. सरस्वतिदेवनिदो निबर्हय प्रजां विश्वस्य मृषयस्य मायिनः उत क्षितिभ्यो वनीरविन्दः विषमेभ्यो अस्रवो वाजिनीवति. अयं तृतीयो मन्त्रः. चतुर्थो मन्त्रः सर्वेषां प्रसिद्धः अस्ति. प्रणो देवी सरस्वती वाजेभिर्वाजिनीवति धीनामवित्र्यवतु
अत्र केचन अवधानेन धीनाम वित्र्यवत् एवं हलन्तं वदन्ति, तत् सर्वथा दुष्टम् अयोग्यम्। अवत् इति रूपमेव न भवति, अवधातोः अवत् इति रूपं कथं भवति? अवधि भवेत् यदि लट्लकारः, अवतु रक्षतु, लोट्लकारः यथा भवतु गच्छतु, तदर्थं वा संस्कृतम् अध्ययम्। महर्षिः पतञ्जलिः महाभाष्ये लिखति, रक्षार्थं वेदानाम् अध्ययं व्याकरणम्। व्याकरणं वेदस्य मुखं मुखस्थाने अस्ति। व्याकरणं किमर्थम् अध्ययम्? व्याकरणं विना यदि कश्चन वेदं पठति सः भ्रान्तः एव, यतोहि मुखं विना कथं वेदस्य स्वरूपपरिचयः भवेत्, कथं वा वेदस्य प्रवेशः अपि भवेत् स्वहृदये। पदानां बोधाय संस्कृतं नास्ति चेत् कथं शक्यते? अस्तु, तस्मात् अत्र धीनाम अवित्रि अवतु उकार, धीनाम अवित्रि अवतु रक्षतु। अस्तु, अस्मिन् मन्त्रे ऋषिः वदति, हे सरस्वती, देवनिदः निबर्हय, देवानां निन्दकाः ये सन्ति, अर्थात् ये दैत्याः, दुष्टाः, राक्षसाः, तान् सर्वान् निबर्हय, विनाशय। सरस्वत्याः अनुग्रहेण, सरस्वत्याः आराधनेन दुष्टदैत्यनाशः तत्र तत्र दृश्यते। यथा रामायणे कुम्भकर्णस्य विषये पश्यामः, कुम्भकर्णः दीर्घकालं तपः अकरोत्, मनसा सह न सात्विकः नैव च उत्तमः, कथं वा दुष्टः, कथं वा राक्षसप्रकृतिः, कथं वा तामसः। एषः यदि वरं याचते तर्हि अवश्यं लोकविनाशः एव। वरेण उन्मत्तः यदि एषः भवेत् तर्हि अत्यन्तं बलवान् एषः सर्वान् नाशयति। देवेषु महती चिन्ता प्रवृत्ता, किं करणीयं, कथं विश्वस्य रक्षणं करणीयं। तदानीं ते सर्वे देवाः सरस्वतीम् उपसृत्य प्रार्थयन्ति, हे मातः अनुग्रहं कुरु, अनुग्रहाण। सा पृच्छति, किं वाञ्छन्ति भोः? इदानीं